श्री सद्गुरु सद्गुरुसायिना Yeah you guys भवे वायिन नमः त्वमेव माता पिता त्वमेव त्वमेव सखा त्वमेव त्वमेव विद्यातृणः त्वमेव त्वमेव सर्वं मम देवदेव बुद्ध्यात्मना वा प्रकृति అద్య సకలం పరస్మై నారాయణాయని సమర్పయామి అశుతం కేశవం రామ నారాయణం రామనారాయణం కృష్ణరామోదరం వాసుదేవం హరి ఇదరం మాధవం గోపికావల్లవం నాయకం రామచంద్రం హరే రామ హరే రామ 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 హరే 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 కృష్ణ హరే కృష్ణ केरे स्तवावे अनन्ता तुला केरे नमावे अनन्ता मुखा सदा सस्वरूपं चिदानन्दकन्दं जगत्सम्भवस्थानसंहारहेतुं स्वभक्ते क्षयामानुषं दर्शयन्तं नमामीश्वरं सद्गुरुं साहिनाथं भवद्वांतविद्वांसमार्ताण्डमिड्यं मनोवागते तं मुनिर्ध्यानगम्यं जगद्व्यापकम्ये लं निर्गुणत्वां रमामेश्वरं सद्गुरुं साईनाथं भवाम्भो बुद्ध्या पर्यादि सेवां तृणां कुर्वतां भोक्तिमुक्ति प्रदन्तां नमामीश्वरं सद्गुरुं सायिनाथम् अनेका श्रुतातर्क्यलीलाविलासै समावेशकृतेषा न वाभिरामं सदा षड्जनै संस्कृतं न मद्भे जनामोदं भक्तभद्र प्रदन्तं नमामीश्वरं सद्गुरुं सायिनाथम् अजन्माद्यमेकं परब्रह्म साक्षात् स्वयं सम्भवं कृपानिधे किल नृणां सर्वार्थसिद्धिप्रद युष्मत्पादरजप्रभावमतुलं धातापि वक्ता क्षमः सद्भक्त्या शरणं कृताञ्जलिपुट सम्प्रापितोऽस्मि प्रभो श्रीमत्साई परेश पादकमलान् ज्ञान्यच्छरण्यं मम साइरूपधर रागोत्तमं भक्तकामविबुध द्रुमं प्रभुम् माययोपहत चित्तशुद्धये चिन्तयाम्यमर्निशं मुदा शरत्सुधांशु प्रतिमं प्रकाशं कृपात पत्रं तव सायिनाथ त्वदीयपादाब्जसमाश्रितानां स्वच्छायया तापमपाकरोतु उपासनादैव त सायिनाथ तस्त्वम् रमेन्मनोन्मे तव पादयुग्मे भृङ्गो यथाब्जे मकरन्दलुब्धः अनेकजल्मार्जितपापसंशयो भवेद्भवत्पादसरोज दर्शनात् क्षमस्व सर्वान्द परान्दपुञ्जकान् प्रसीद साये षद्गुरोदयानुधे श्री साईनाथचरणामृतपोतचित्तास्सत्पादसेवनरतः सदतञ्च भक्त्या संसारजन्यर्ध्वनिर्गतास्ते कैवल्यधामपरमं समवाप्नुवन्ते स्तोत्रमेतत्पठेद्भक्त्या यो नरस्तन्मना सदा सद्गुरो साईनाथस्य कृपापात्रं भवेध्रुवं रुसो मम प्रियाम्बिका गुरु साई माम पुसो भगिनी बन्धुहि श्वशुरसा सुबाई रुसो नदत्त गुरुषाई मा मजवरी रुसो पुसो न सुन बाइ मजन भ्रातृजाया पुसो पुसो न प्रियसो ये प्रियसगे न पुसो सो सुरदना सखा स्वजननाप्त बन्धु पुषो परे न पुसो मरि कथे रुषो उषो न बला मूले तरुणरुधहिना पुसो पुसो न गुरुधा कुटे थोरसाने सो न च भले भूरे सुजनसाधुनेनापुषो वरे न गुरुषायि मामज जवरे कदेहि रुषो रुसो रुसो चतुरतत्वविद्विबुधप्राज्ञानीरुषो रुसो, रुसो हि विदुषी श्रिया कुशलपण्डिता हि समहिपते यति भज कापसे हे रुसो न दुरु मजवरी कधे हे ऋषो रुसो कवि ऋषे मुनि अनघषे धयोगे रुसो रुसो, रुसो।, रुसो हि गृह देवता निकुल ग्राम दे सो खल पिशाच हि मलिन डाकिने हे रुसो न गुरु साई माम जवरि कधि रुसो रुसो मृग खग कृमि अखिल जेव अशिव भाव मागे कसो प्रपञ्च मन हेरु हरि ओम ओ यमयज्तवास्ता धर्मा प्रथम सन्न देश महिमा न पूर्वे साध्या सी देवा ओ राजधिराजा प्रसय साहिने नमो वयम वै श्रवनाय कर्महे समे कामान काम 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 कामेश्वरो वै श्रवणो दधातु कुबेराय वै वैश्रवणाय महाराजाय नमः ॐ स्वस्ते साम्राज्यं भोज्यं स्वाराज्यं वैराज्यं पारमेष्ठं राज्यं महाराज्यमाधिपत्यमयं समन्तपर्या सार्वभौमः सार्वायुशान्तादा परार्धात् पृथिव्यै समुद्रपर्यन्ताया हे कराळिति तदप्येष श्लोकोऽभिगीतो मरुतः परिवेष्टारो मरुतस्यावसङ्ग्रहे आवीक्षितस्य कामप्रियेर्विश्वे देवा श्रीनारायण वासुदेवाय सच्चिदानन्द सद्गुरु महाराज की जय करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमविहितं वा सर्वमे सर्वमेतत्क्षमस्व जय जय करुणाब्धे श्री साईनाथ श्री श्रीसच्चिदानन्द सद्गुरु साईनाथ महाराज No!